ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां स्थलविशेषे कर्तृत्वमपि लक्ष्यते इति दृष्टमासीत्। कर्तृत्वत्वेन कर्तृत्वं लक्ष्यते इति तदभिप्रेत्य इदानीं निरूपणं क्रियते। वस्तुतस्तु कर्तृत्वत्वेन कर्तृत्वबोधार्थं कर्तृत्वे लक्षणा न तु कर्तरि इति स्वसिद्धान्तप्रतिपादनाय उपक्रमते इदं चेति। कर्तृत्वत्वेन कर्तृत्वबोधार्थं कर्तृत्वे लक्षणा स्वीक्रियते। वैदिकवाक्येषु सामान्यतस्तथा भवति इति। न तु कर्तरि कर्तरि इति तथा नाम सर्वत्र इदं नास्ति। न तु कर्तरि इति न कर्तरि लक्षणम् एव नास्ति इति न। वैदिकस्थलेपि व्रीहीन् अवहन्ति इत्यस्मिन् स्थले तत्र अन्यस्य सामान्यतः पत्न्यादिकर्तृत्वादि अपेक्षा नास्ति। प्रयोजककर्तृत्वम् इत्याद्यपेक्षया ध्वर्योः एव तत्र कर्तृत्वमस्ति। अतः तादृशस्थले अपेक्षा नास्ति वस्तुतः। सामान्यतः यजेत सुरगकामः यत्र उभयोः अधिकारः स्पष्टतया क्लिप्तः अस्ति तादृशस्थले कर्तृत्वे लक्षण, अन्यस्मिन् स्थले कर्तरि लक्षण इति स्वसिद्धान्तप्रतिपादनाय उपक्रमते इदञ्चेति। इदञ्च नाम कर्तृत्वकर्मत्वे लक्ष्यतावच्छेदिकीकृत्य कर्तृकर्मणोः लक्षणाश्रयणम् इत्यर्थः। कर्तृत्वं लक्ष्यतावच्छेदिकीकृत्य कर्तरि, कर्मत्वं लक्ष्यतावच्छेदिकीकृत्य कर्मणि च या लक्षणा उक्ता यन्निरूपणं कृतं तत् इदञ्च औत्सर्गिकीं रीतिमनुसृत्य औत्सर्गिकीं रीतिं सामान्यरूपां व्यवहारे स्थितां रीतिं व्यवहारे सामान्यतः कथमस्ति तां रीतिमाश्रित्य निरूपणं कृतं। तर्हि सिद्धान्ते किमभिप्रेतम् इत्यतः यत्र सिद्धान्ते किमभिप्रेतं सिद्धान्ते इदमप्यभिप्रेतं वस्तुतः फलविशेषे कर्तृत्वे अपि लक्षणा भवति इति युज्यते। यत्र तु लक्ष्ये इत्यर्थः षष्ठोक्तन्यायेनेति। अत्र षष्ठोक्तन्यायेन अस्ति। लिङ्गविशेषनिर्देशात् संयुक्तम् ऐतिशायनः इत्यादि षष्ठाध्यायप्रथमपादतृतीयाधिकरणे क्रियाः अप्यधिकारः उक्तः। लिङ्गविशेषनिर्देशात् संयुक्तम् ऐतिशायनः इत्यादि तत् तादृशसूत्रयुक्ते अधिकरणे षष्ठाध्याये प्रथमे पादे तृतीयमधिकरणं तस्मिन् अधिकरणे स्त्रियाः अप्यधिकारः उक्तः इत्येवं स्त्रीणामपि यागादिषु अधिकारः अस्ति। ततः सिद्धे द्वयोरप्यधिकारे किं दम्पती पृथक् पृथक् यजे जातां उत सः इति चिन्तायां स्ववतोस्तु वचनादैककर्म्यं स्यात् इत्यादि चतुर्थाधिकरणे दम्पत्योः सहाधिकारः सिद्धान्तितः तेन न्यायेन इत्यर्थः। ततः सिद्धे द्वयोरप्यधिकारे द्वयोः पतिपत्न्योः अप्यधिकारः सिद्धः। अथवा पतिपत्न्योः नाम पुरुषस्य स्त्रियश्च अधिकारः सिद्धः। तर्हि पृथक् पृथक् यजेयातां तर्हि पृथक् पृथक् यागः कर्तव्यो वा अथवा मिलित्वा यागः कर्तव्यो वा इति दम्पती इति चिन्तायां स्ववतोस्तु वचनादैककर्म्यं स्यात् इति सूत्रस्थ अधिकरणे चतुर्थाधिकरणे नाम षष्ठाध्याये प्रथमे पादे चतुर्थाधिकरणे दम्पत्योः सहाधिकारः सिद्धान्तितः अस्ति, मिलित्वा अधिकारः अस्ति। स्वातन्त्र्येण नाम पृथक् पृथक् अधिकारो नास्ति इत्येवं तेन न्यायेन षष्ठोक्तन्यायेन नाम अयं न्यायः। प्रथमतः स्त्रियः अप्यधिकारः साधितः, अनन्तरं पृथक् पृथक् अधिकारो नास्ति सहाधिकारः इत्येवं व्यवस्थाप्यते इति। आश्रयानैकत्वग्राहकं प्रमाणान्तरमस्ति। आश्रयानैकत्वे इति आश्रयस्य कृत्याश्रयस्य कर्तृनानात्वग्राहकमित्यर्थः। आश्रयस्य नाम कृत्याश्रयस्य कस्य आश्रयः इति चेत् कृतेराश्रयः तस्य नाम कर्तुः तदेव अनेकत्वं नाम कर्तृनानात्वग्राहकं प्रमाणं प्रमाणान्तरं किं तत् साधकं सहाधिकाररूपं प्रमाणान्तरं कर्तृनानात्वसाधकं प्रमाणान्तरं किम् इदमेव सः अधिकारः अस्ति इति यद् अधिकरणे उक्तः न्यायः
इत्यस्य अधिकरणे उक्तः यः न्यायः स एव अस्ति, तदेव प्रमाणमस्ति। दम्पत्योः तदेव अत्र निरूप्यते प्रत्येकं प्रयोगे अन्यतरकर्तृक आज्यावेक्षण अन्वारम्भणादिपदार्थलोपेन कर्मवैगुण्यापत्तेः तद्वारणाय सः प्रयोगस्यैव अवश्य आश्रयणीयतया जायापत्योः कर्त्रोः नानात्वस्य अवश्यं भावित्वम् इति भावः। यदि प्रत्येकम् अधिकारः इत्येवम् उच्यते, कर्तृत्वम् इत्येवमुच्यते, तर्हि यजमानकर्तृकप्रयोगे पत्नी नास्ति। पत्नीकर्तृकप्रयोगे तु यजमानो नास्ति। अतः प्रत्येकं यदि प्रयोगः स्वीक्रियते, अन्यतरकर्तृक आज्यावेक्षण इदानीं यजमानस्य यः प्रयोगः तत्र पत्नी नास्ति इति कृत्वा पत्नीकर्तृकं यद् आज्यावेक्षणं तत्र लुप्तं स्यात् अन्वारम्भणादि तत्र सङ्कल्पकाले यजमानस्य पत्न्या यजमानस्य स्पर्शः कर्तव्यः, तादृशपदार्थः अपि लुप्येत इति कर्मवैगुण्यं स्यात् इत्येवम् एकम्। इदानीं पत्नीकर्तृकः यः प्रयोगः अस्ति तत्र पतिकर्तृकं यदाज्यावेक्षणं तन्न स्यात्, यतोहि पत्नीकर्तृकप्रयोगे पत्युः तत्र अन्तर्भावो नास्ति इति कृत्वा अन्वारम्भणपदार्थः तत्रापि लभ्येत, यतोहि लुप्येत। किमर्थं तत्र पतिः एव तस्मिन् प्रयोगे नान्तर्भूतः, तर्हि कस्य अन्वारम्भः कर्तव्यः इत्येवम्। अतः कर्मणः लोपेन वैगुण्यं तत्र स्यादित्येवमापत्तिरस्ति इति। अतः सः प्रयोगः अवश्यम् आश्रयणीयः अस्ति। अतः जाजापत्योः कर्त्रोः नानात्वम् अवश्यं भावि इति भावः। तदाह यथा दम्पत्योः तयोः कर्तृनानात्वम् इति किमादाय उच्यते इति चेत् दम्पती इत्यादिकमादाय उच्यते। यथा दम्पत्योः तत्र विधिवाक्ये नाम लक्ष्ये विधिवाक्ये स्वर्गकामो यजेत इति विधिवाक्ये इत्यादौ विधिवाक्ये एकवचनश्रवणात् धातोत्तरम् आख्यातैकवचनश्रवणात् यजेत इत्येकवचनमस्ति इति तादृश एकवचनश्रवणात् आश्रयलक्षण कर्तृलक्षण एकवचनश्रवणात् न आश्रयलक्षण इत्यस्ति, कर्तरिलक्षण इति तु नास्ति इत्येवम्। कर्तरिलक्षणा तु न भवति। अनन्वय अनन्वयापत्तेः एकत्व अनन्वयापत्तेः इत्येवमुक्तम्। आख्यातार्थ एकत्वस्य लक्षिते द्वित्वविशिष्टे कर्तृत्वविशिष्टे अन्वय अयोगादित्यर्थः। आख्यातार्थः एकत्वं तस्य लक्षितः यः कर्ता कर्तृत्वविशिष्टः यः कर्ता सः लक्षितः अस्ति। इदानीं सः वस्तुतः कथमस्ति, द्वित्वविशिष्टः अस्ति। द्वित्वविशिष्टः लक्षितः इति न, द्वित्वविशिष्टः वस्तुतन्त्रे सः द्वित्वविशिष्टः अस्ति, लक्षितः अस्ति कर्ता कर्तृत्वविशिष्टः। तत्र आख्यातार्थः यः यदेकत्वं तस्य तत्र अन्वयः न भवति इत्येव। ननु अनन्वयपरिहाराय आख्यातस्य द्वित्वे लक्षणा स्वीक्रियताम् अतस्तत्र द्वित्वलक्षणानां प्रमाणाभावः। एकत्वस्य यद्यन्वयः न भवति तर्हि द्वित्वे लक्षणां स्वीकुर्वन्तु। कर्तृत्वे लक्षण इति किमर्थमुच्यते, एकत्वस्यैव द्वित्वे लक्षणा अपि सम्भाव्यते किल इति चेत् इति प्रश्नः। तत्र उच्यते द्वित्वलक्षणायां किञ्चित् प्रमाणं नास्ति इति। एकत्वबोधक एकवचनस्य द्वित्वलक्षणायामिति, तस्य द्वित्वलक्षणायाम् एकत्वबोधक एकवचनस्य द्वित्वलक्षणायां प्रमाणं नास्ति। प्रमाणाभावादिति दम्पत्योः एकप्रयोगे प्रमिते एकवचनोपात्त एकत्वस्य अन्वय अयोगे खलु द्वित्वे लक्षणा आश्रयणीया स्यात्। प्रकारान्तरेण तदन्वयसम्भवात् तल्लक्षणा न प्रमाणवती इत्याशयः। किमर्थं प्रमाणं नास्ति, अन्वयः अनुपपन्नश्चेत् लक्षणा भवति। अत्र तु कर्तृत्वे लक्षणां नाम
आख्यातस्य कर्ता तु लक्ष्यः अर्थः अस्ति एव। नाम सामान्यतः कर्तरिलक्षणम् उच्यते एव। इदानीं कर्तरिलक्षणमनुक्त्वा यदि कर्तृत्वे लक्षणं निरूप्यते तर्हि पुनः शक्यार्थस्य त्यागः न कृतो भवति। एकत्वरूपशक्यार्थस्य त्यागो न कृतो भवति इत्येव। अतः एकस्य कस्यचित् अन्यथाकरणं कर्तव्यमेव। तर्हि लक्ष्यार्थस्यैव अन्यथाकरणं कुर्वन्तु, शक्यार्थस्य अन्यथाकरणं मास्तु इत्येवम् अभिप्रायः अस्ति। दम्पत्योः एकप्रयोगे प्रमिते एकवचनोपात्त एकत्वस्य अन्वय अयोगे खलु द्वित्वे लक्षणाश्रयणे एकत्वं नैव उपपद्यते चेत् द्वित्वे लक्षणाश्रयणीया स्यात्। प्रकारान्तरेण तदन्वयः सम्भवति। यदि आख्यातेन कर्तृत्वं लक्ष्यते एकत्वान्वयः सम्भवति, तर्हि तत्र एकत्वस्य एकवचनस्य द्वित्वे लक्षणं मास्तु, प्रमाणं नास्ति। वस्तुतः पूर्वं निरूपितं तत्र द्वित्वम् इत्येव वक्तुं न शक्यते। पत्न्यनेकत्वे सति बहुत्वादिकमपि स्यात्। अतः न तदाश्रयोऽपि। तदाश्रयः नाम कर्तृत्वस्य आश्रयः नाम कर्ता। तस्य आश्रयस्य अर्थादेव बोधोपपत्तेः इति। अर्थादेव नाम आक्षेपादेव बोधोपपत्तेरिति क्रियाक्षिप्तयोः कर्तृत्वतदाश्रययोर्मध्ये आवश्यकांशे एव शाब्दत्वसिद्ध्यर्थं लक्षणा। आश्रयस्तु आक्षेपादेव बोध्यते इति भावः। तत्र क्रिया अस्ति, क्रियया कर्ता आक्षिप्यते इत्येवं। कर्ता आक्षिप्यते नाम कर्तृत्वविशिष्टः कर्ता आक्षिप्यते इत्येवम्। अतः उभयोः अप्याक्षेपः अस्त्येव। कर्तृत्वतदाश्रययोर्मध्ये आक्षिप्तयोः कर्तृत्वतदाश्रययोर्मध्ये शाब्दत्वसिद्धिः अपेक्षते इत्येतदर्थं किं स्वीक्रियते? लक्षणा स्वीक्रियते। तच्च इदानीं प्रकृते कर्तृत्वांशे लक्षणा स्वीकृता एव अस्ति। आश्रयस्तु अर्थादेव लभ्यते इति कृत्वा पुनः तत्र लक्षणायाः अपेक्षा नास्ति इत्येवम्। पुनः अत्र इष्यते च इत्येवम्। एवं रूपेण बोधः क्वचित् दृष्टो वा कर्तृत्वत्वेन कर्तृत्वमिति इति चेत् तदर्थं संवादः प्रदर्श्यते। संवादार्थमाह इष्यते चेति। तृतीयादावित्यादिपदेन कृद्योगनिमित्तककर्तृषष्ठ्याः ग्रहणं चैत्रस्य पाकः इत्येवं रीत्या तृतीय आदिशब्देन तत्र षष्ठी अपि स्वीकर्तुं कर्तृषष्ठी या अस्ति सापि स्वीकर्तुं शक्यते। तृतीयादु सः परं शक्त्या तत्र सः नाम कर्तृत्वत्वेन कर्तृत्वबोधः। कर्तृत्वत्वेन कर्तृत्वबोधः शक्त्या तत्र भवति। तत्र नाम तृतीयादिषु स्थलेषु भवति, अत्र नास्ति। आख्यातस्थले तु लक्षणं तत्र नाम तृतीयास्थले शक्त्या इति कर्तृकरणयोस्तृतीया इत्यस्य शक्तिग्राहकत्वात्। अतः तत्र अनभीतयोः कर्तृकरणयोस्तृतीया इति तत्र धर्ममादाय मीमांसकैर्विचारः क्रियते इति कृत्वा कर्तृत्वं शक्यार्थः अस्ति। अत्र तु तत्र शक्त्या अत्र तु लक्षणे इत्येवमस्ति। तत्र नाम को इति चेत् आख्याते तु कृद्योगनिमित्तकषष्ठ्यन्तेऽपि लक्षणया एव तत्त्वेन तद्बोधः। यतोहि तत्र कृद्योगनिमित्तकषष्ठ्यन्ते नाम चैत्रस्य पाकः इत्यस्मिन् स्थलेपि लक्षणयैव तत्त्वेन तद्बोधः। लक्षणे नाम कर्तृत्वत्वेन कर्तृत्वबोधः लक्षणया एव भवति। किमर्थं कर्तृकर्मणोः कृति इत्यस्य लाक्षणिकानुशासनत्वात्। लाक्षणिक अनुशासनमस्ति। तत्र सम्बन्धत्वेन कर्तृत्वबोधः अस्ति चेत् शक्त्या शेषे षष्ठी इत्यनेन अग्रे अस्मिन्नेव षष्ठीप्रकरणे आयाति। सम्बन्धत्वेन कर्तृत्वं बुध्यते चेत् शक्तिः, कर्तृत्वत्वेन कर्तृत्वं बुध्यते चेत् लक्षणा एव इत्येवम् इति। तत्रैव च साक्षात्सम्बन्धेन एकत्वान्वयः। तत्रैव नाम कर्तृत्वत्वेन लक्षिते कर्तृत्वे एव इत्येवं। कर्तृत्वत्वेन लक्षिते कर्तृत्वे एव साक्षात्सम्बन्धेन एकत्वान्वयः। आश्रये कर्तरि न त्वाश्रये तस्य द्वित्वादित्यस्ति। आश्रये नाम कर्तरि तस्य जायापतिरूप आश्रयस्य द्वित्वात् साक्षात्सम्बन्धेनैव आश्रयत्वसम्बन्धेनैव। साक्षात्सम्बन्धो नाम आश्रयतादिसम्बन्धः। एवञ्च
प्रकृते कर्तृत्वाश्रयस्य द्वित्वात् तत्र एकत्वान्वय असम्भवात् न आश्रयलक्षणात् किन्तु विशेषणीभूते तदन्वययोग्ये व्यासज्यवृत्तित्वेन कल्पिते कर्तृत्वे एव। कर्तृत्वाश्रयस्य द्वित्वात् पतिः एवं च पत्नी इत्युभौ वर्तेते। तस्मात् तत्र एकत्वान्वयः न भवति। आख्यातोपात्त एकत्वस्य अन्वयो न भवति। अतः तत्र आश्रयलक्षणा न स्वीक्रियते। आश्रयलक्षणा स्वीक्रियते चेत् पुनः शक्यार्थस्य एकत्वस्य त्यागः कर्तव्यः स्यात्। शक्यार्थत्यागाद्यपेक्षया कर्तरि तु लक्षणा एव अस्ति, कर्तृत्वं लक्ष्यते। तर्हि एकः शक्यार्थः न त्यक्तो भवति। अतः विशेषणीभूते तदन्वययोग्ये नाम आख्यातोपात्तमेकत्वं यत्र अन्वेतुं प्रभवति तादृशः अर्थः एव तत्र लक्ष्यते। स च अर्थः पुनः व्यासज्यवृत्तिः। किमर्थम् एकं कर्तृत्वम् इत्युच्यते दम्पत्योः इति। अतः व्यासज्यवृत्तित्वं तादृशकर्तृत्वम् एव तत्र लक्ष्यते एवम्। तथा च अन्यत्र समानाभिधानश्रुत्या एकत्वस्य भावनायां सामानाधिकरण्यसम्बन्धेन अन्वयेऽपि लक्षिते कर्तर्यन्वयस्य पार्ष्ठिकस्य स्वीकारेऽपि प्रकृते तस्य प्रथमतः भावनायां निरुक्तसम्बन्धेन अन्वयेऽपि योग्यत्वात् लक्षिते कर्तृत्वे एव पार्ष्ठिकान्वयस्वीकारे न किञ्चित् बाधकं भावः। साक्षात् सम्बन्धेन कर्तृत्वे अन्वेति इति यदि निरूपणं क्रियते तर्हि सर्वेषाम् आख्यातार्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति लिङ्ग अनन्वयि पदजन्योपस्थितिः कारणम् इत्येवं सामान्यतः कार्यकरणभावः उच्यते। पूर्वमपि अयं विचारः आगतः आसीत्। सङ्ख्या कालः विधिः इति तत्सर्वं कर्तव्येव अन्वयं प्राप्नुवन्ति इत्येवं सर्वम् अन्वयं प्राप्नोति इत्येवं पूर्वं निरूपितं। तर्हि इदानीम् आख्यातोपात्तमेकत्वं लक्षिते कर्तृत्वे यदि साक्षात् सम्बन्धेन अन्वेति तर्हि पूर्वोक्तः कार्यकारणभावः भग्नः स्यात् किल। आख्यातार्थ भावनातिरिक्त आख्यातार्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति लिङ्ग अनन्वित नाम तादृशलिङ्ग अनन्वय आख्यविशेषतासम्बन्धेन आख्यातपदजन्योपस्थितिः कारणमित्येवं रूपेण यः कार्यकारणभावः भावनाविषयक उपस्थितिः कारणमित्येवं यः कार्यकारणभावः सः भग्नः स्यात्। कथं तत्र आख्यातार्थः भावनातिरिक्त आख्यातार्थः एकत्वं तन्निष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबोधः इदानीं कर्तृत्वे अस्ति, परन्तु तत्र विषयता नाम भावनाविषयक उपस्थितिर्नास्ति इत्येवं कर्तृत्वविषयक उपस्थितिरस्ति, भावनाविषयक उपस्थितिर्नास्ति इत्येवं व्यभिचारः। अतः तादृशव्यभिचारवारणार्थं भावनायामेव अन्वयः अङ्गीकार्यः, अन्यथा कार्यकरणभावान्तरं कल्पनीयं, गौरवं भवति। तदपेक्षया एककार्यकारणभावलाघवानुरोधेन एकत्वस्य भावनायामेव अन्वयः वक्तव्यः। तर्हि अत्र साक्षात् सम्बन्धेन कर्तृत्वे अन्वयः इति कथम् इति प्रश्ने सति इदमुक्तम्। तथा च अन्यत्र समानाभिधानश्रुत्या एकत्वस्य भावनायां सामानाधिकरणसम्बन्धेन अन्वयेऽपि समानाभिधानश्रुतिरस्ति, अतः एकत्वं भावनायामेव अन्वेति केन सम्बन्धेन सामानाधिकरण्यसम्बन्धे। अन्यत्र नाम चैत्रः गच्छति इत्यादिषु स्थलेषु यत्र आश्रयानेकत्वग्राहकप्रमाणं नास्ति तत्र सामानाधिकरणसम्बन्धेन भावनायाम् अन्वयति लक्षिते कर्तरि अन्वयस्य पार्ष्ठिकस्य स्वीकारेऽपि। तर्हि कर्तरि एकत्वमिति कथम् अवगम्यते? पार्ष्ठिकबोधवेलायाम् अवगम्यते। यस्मात् कर्तृसमवेता ऋतौ एकत्वं सामानाधिकरण्येन अन्वेति तर्हि एकत्वं कर्तृनिष्ठम् इति तु पार्ष्ठिकबोधवेलायाम् अवगम्यते एव। सामानाधिकरण्याश्रयत्वेन कर्ता तत्र प्रविष्टः एव। अतः पार्ष्ठिकबोधवेलायाम् एकत्वं कर्तृनिष्ठत्वेन यथा अवगम्यते तद्वत् तत्रापि प्रकृते तस्य प्रथमतः भावनायां निरुक्तसम्बन्धेन अन्वयेऽपि तस्य नाम एकत्वस्य प्रथमतः आदिमशाब्दबोधवेलायां भावनायां निरुक्तसम्बन्धेन अन्वयेऽपि सामानाधिकरण्यसम्बन्धेन अन्वयः स्वीक्रियते चेदपि तदुत्तरकाले बाधादिप्रतिसन्धानुरोधेन योग्यत्वात् पार्ष्ठिकबोधवेलायां लक्षिते कर्तृत्वे एव पार्ष्ठिकान्वयस्वीकारे न किञ्चित् बाधकम्। पार्ष्ठिकान्वयबोधवेलायां कर्तृत्वे एव अन्वयः स्वीक्रियते इत्येव।
नाम साक्षात्सम्बन्धेन कर्तृत्वे एव अन्वेति इत्यस्य कः अभिप्रायः? प्राथमिकबोधवेलायामपि कर्तृत्वे एव अन्वेति इति न। तथा सति कार्यकारणभावभङ्गः स्यात्। अतः पार्ष्ठिकबोधवेलायामेव तत्र अन्वेति इत्येवमर्थः ग्राह्यः। एतेन यत् तन्त्ररत्नादौ एकवचनस्य उपपत्तिः द्वेधा प्रदर्शिता तस्याः अयुक्तत्वं ध्वनयति। अत्र यजेत स्वर्गकामः इत्यादिषु स्थलेषु एकवचनं द्वेधा उपपादयितुं शक्यते इत्येवम् अंशः निरूपितः तन्त्ररत्नादौ। तन्न समीचीनम् इत्यंशः अत्र द्योतितः भवति। आचार्यैः खण्डदेव आचार्यैः अयमंशः अत्र द्योतितो भवति। तथा हि अग्निशोमयोः इव देवतात्वं भिन्नयोः अपि दम्पत्योः संसृष्टद्रव्ययोः पृथक् स्वतन्त्रीभवितुम् अप्रभवतोः एकमेव स्वातन्त्र्यलक्षणं कर्तृत्वम् न तु सत्रिवत् कर्तृत्वभेदः इत्येकवचनं युक्तमेव। अग्निशोमादि दृष्टान्तेन उच्यते। तत्र अग्निशोमयोः यथा देवतात्वमस्ति तादृशदेवतात्वं दृष्टान्तीकृत्य अत्र दम्पत्योः कर्तृत्वमुच्यते। अतः भिन्नयोः अपि दम्पत्योः संसृष्टद्रव्ययोः द्रव्ये विभागः नास्ति। इदं पत्न्याः द्रव्यम् इदं पत्युः द्रव्यम् इत्येवं विभागो नास्ति, परस्परं संसर्गः अस्ति। अतः संसृष्टं द्रव्यं ययोः तादृश संसृष्टद्रव्ययोः दम्पत्योः पृथक् स्वतन्त्रीभवितुम् अप्रभवतोः इत्यस्य कः अर्थः? पार्थक्येण एतेषां स्वातन्त्र्यं नास्ति। पतिं त्यक्त्वा पत्नी एकाकिनी अनुष्ठानं कर्तुं प्रभवति इत्यपि नास्ति। पत्नीं त्यक्त्वा पतिः एकाकी यागानुष्ठानं कर्तुं प्रभवति इत्यपि नास्ति। स्वातन्त्र्येण पृथक् स्वातन्त्र्यं नास्ति। अतः पृथक् स्वतन्त्री भवितुम् अप्रभवतोः इति सामर्थ्यं नास्ति। अतः एकमेव स्वातन्त्र्यलक्षणं कर्तृत्वं। कर्तृत्वं नाम किं? स्वातन्त्र्यम्। इदं च एकमेव अस्ति। स्वातन्त्र्यं को वर्तते? उभयोर्मिलितमस्ति। अतः स्वातन्त्र्यलक्षणं कर्तृत्वं तदेकमेव अस्ति। न तु सत्रिवत् कर्तृत्वभेदः इत्येकवचनं युक्तमेव। तत्र सत्रानुष्ठानकाले ये यजमानाः वर्तन्ते, यजमानाः एव ऋतुजः वर्तन्ते, तेषां पृथक् पृथक् कर्तृत्वमस्ति। नाम यजमानः इत्यस्य कः अभिप्रायः? दम्पतियुगलं नाम 17 भवति। अतः तत्र 17 कर्तृत्वं भिन्नं भिन्नं। तत्र होता तस्य पत्नी अनयोः कर्तृत्वमेकम्, एवञ्च अध्वर्युः तस्य पत्नी तत् कर्तृत्वमेकम्, एवञ्च ब्रह्मा तत् पत्नी तत् कर्तृत्वमेकम्, अनन्तरम् उद्गाता तत् पत्नी तत् सम्बन्धी कर्तृत्वमेकम् इत्येवं रूपेण तत्र कर्तृत्वभेदः अस्ति। तादृशस्थितिरत्र नास्ति। सत्रिणां यथा कर्तृत्वभेदः तद्वदत्र नास्ति इति कृत्वा अत्र एकवचनं युज्यते। स्वातन्त्र्यमेकमेव अस्ति इति कृत्वा तदभिप्रायेण अत्र एकवचनम् उपपादयितुं शक्यते इति तन्त्ररत्ने एका रीतिः उक्ता। तत्र सत्रिवत् कर्तृत्वभेदः न भवति इत्युक्तं। तर्हि सत्रिस्थले का गतिः इति निरूप्यते। सत्रिणां हि पृथग् द्रव्यतया पृथगेव द्रव्यवत् कर्तृशक्तिः। सत्रिणां पृथक् द्रव्यत्वमस्ति। नाम यजमानस्य ब्रह्मणः यद्द्रव्यं तत् होतुर्नास्ति, होतुः यद्द्रव्यं तदध्वर्योर्नास्ति इत्येवं पृथक् द्रव्यत्वमस्ति। नाम यजमानस्य नाम ब्रह्मणः यद्द्रव्यं तत्र होतुः स्वाम्यं नास्ति, होतुः यद्द्रव्यं तत्र अध्वर्योः स्वाम्यं नास्ति इति। अत्र पतिपत्नीस्थले कथं भवति? पत्न्याः यद्द्रव्यं तत्र पत्युः स्वाम्यमप्यस्ति, पत्युः यद्द्रव्यं तत्र पत्न्याः अपि स्वाम्यमस्ति, तद्वदत्र नास्ति। अतः पृथगेव कर्तृशक्तिः। कर्तृशक्तिर्नाम कर्तृत्वम्। द्रव्यं यथा पृथक् पृथगस्ति तत्तत् ऋत्विक्सम्बन्धिद्रव्यं यथा पृथक् पृथगस्ति इति कृत्वा कर्तृशक्तिः अपि पृथक् पृथगेव भवति। नाम कर्तृत्वमपि भिन्नं भिन्नं। वाचनिक अनेककर्तृत्वसिद्ध्यर्थं तु कर्तॄणां साहित्यम्। तत्र अनेककर्तॄणां साहित्यं नाम तर्हि कथं तत्र
अनेके कर्तारः अनुष्ठानं कुर्वन्ति वचनमस्ति इति। अतः किञ्च वचनम् उपेयुः इत्येवं रूपेण वर्तते इति कृत्वा अतः वाचनिक अनेककर्तृत्वं यदस्ति तत्सिद्ध्यर्थं साहित्यं तत्र अवगमं कर्तॄणां साहित्यम् इत्येवम्। इह तु तथा नास्ति। सहैव कर्तृत्वमिति इयान् विशेषः। सः एव कर्तृत्वं नाम एकमेव कर्तृत्वमस्ति, भिन्नं कर्तृत्वं नास्ति। यतो हि द्रव्यं संसृष्टमस्ति इति। अतः इति भेदः अस्ति। सत्यपेक्षया दम्पत्योर्भेदः एवं रूपेण अस्ति। अतः संसर्गाभिप्रायमेकवचनम् इति। एकमेव स्वातन्त्र्यमित्येव तयोः यः संसर्गः सः एकः एव अस्ति सम्बन्धः इत्येवं। यद्वा तत्र द्वेधा उच्यते एकवचनस्य उपपत्तिर्द्वेधा प्रदर्श्यते इत्युक्तम्। एका रीतिः युक्ता इदानीं द्वितीया रीतिः। यद्वा मिथुनकारकत्वाभिप्रायमेकवचनम्। कः अर्थः इति चेत् एकं हि मिथुनं दम्पती मिथुनपदञ्च स्वर्गकामपदम् इति कर्तव्यतालोचनया अवगतम् इति तदभिप्रायमेकवचनमिति तन्त्ररत्नकारादीनाम् आशयम्। मिथुनकारकम् अभिप्रेत्य एकवचनमस्ति। मिथुनकारकत्वं नाम मिथुनं नाम युगलमित्यर्थः। अतः मिथुनं दम्पती दम्पती नाम मिथुनं युगलमस्ति तत्र। अतः स्वर्गकामपदं मिथुनपदञ्च स्वर्गकामपदम् अत्र स्वर्गकामपदं मिथुनसम्बन्धी अस्ति नाम युगलसम्बन्धी अस्ति इति कृत्वा इदं कथम् अवगम्यते इति कर्तव्यतालोचनया अवगतमस्ति इत्येवं रूपेण। अतः तदभिप्रायमेकवचनं नाम स्वर्गः स्वर्गं कामयते इति स्वर्गकामः तत्रापि स्वर्गं मिथुनेन काम्यते स्वर्गः मिथुनेन काम्यते स्वर्गं कामयते यन्मिथुनं सः तत् स्वर्गकामः नाम सः स्वर्गकामः नाम मिथुनाभिप्रायेण अस्ति इति इति इदा कदा अवगम्यते इति कर्तव्यतालोचनया अवगम्यते इदं सर्वम् अवगम्यते स्वर्गं कामयते यः इति न स्वर्गं कामयते यद्युगलं यन्मिथुनं स्वर्गं कामयते सः समुदायः स्वर्गकामः इत्येवं तत्र स्वीक्रियते। अतः स्वर्गकामशब्दः पुरुषपरः नास्ति समुदायपरः अस्ति मिथुनपरः अस्ति इत्येवम् अवगतमस्ति। अतः मिथुने एकत्वं तु अस्ति एव तदभिप्रायमेकवचनमिति तन्त्ररत्नकारादीनाम् आशयः। अतः एकत्वं द्वेधा प्रदर्शयितुं शक्यते संसर्गाभिप्रायेण वा अथवा मिथुनाभिप्रायेण वा इत्येवं न युज्यते। शाब्देन संसर्गेण शाब्द एकत्वान्वयायोगात् प्रतिपत्न्योः यः संसर्गः स्वातन्त्र्ये एकमेव स्वातन्त्र्यमित्यादि यदुक्तम् अथवा प्रतिपत्न्योः यः संसर्गः स च संसर्गः एकः भवतु नाम परन्तु सः संसर्गः क्व प्रविष्टः अस्ति शाब्दबोधे नैव क्वचित् प्रविष्टः अस्ति केन पदेन नैव बुद्धः अस्ति अतः तत्र एकत्वस्य अन्वयः वक्तुं न शक्यते शाब्दस्य अशाब्देन सह अन्वयस्तु न भवति न हि शाब्दमशाब्देन अन्वयति इति न्यायात् अतः संसर्ग अभिप्रायमेकवचनम् इत्यपि वक्तुं न शक्यते संसर्गः केनापि पदेन न प्रतीयते संसर्गः नाम प्रतिपत्न्योः यः संसर्गः सः स तु केनापि पदेन न बुध्यते इति कृत्वा अत्र पुनः श्रमः अस्ति तदभिप्रायेण निरूपणं कर्तुं न शक्यते प्रकरणपर्यालोचनया एव स्वर्गकामपदस्य व्यक्तिद्वयपरत्वावसायेऽपि मिथुनपरत्वे प्रमाणाभावात् एकवचन अनुपत्तेः तदवस्थत्वाच्च यद् यद् उक्तम् इति कर्तव्यतालोचनया स्वर्गकामशब्दः मिथुनपरः इत्येवं यदुक्तं तद् मिथुनपर नाम व्यक्तिद्वयपरत्वम् इति वक्तुं शक्यते परन्तु मिथुनपरत्वम् इत्यादि इत्येव अस्ति इत्यत्र किञ्चित् प्रमाणं नास्ति अतः पुनः एकवचन अनुपपत्तिः तदवस्थं पुनः मिथुनम् इति यदि नैव बुद्धं तर्हि पुनः एकत्वं तत्र अन्वेतुं न प्रभवति इत्येवम् अतः शाब्दत्वसिद्ध्यर्थम् अनुपस्थिते संसर्गे मिथुनेव अवश्यं लक्षणा स्वीकार्या यदि मिथुने एकत्वं संसर्गे एकत्वम् इत्यादि उच्यते तर्हि अवश्यं संसर्गे वा लक्षणा स्वीकार्य मिथुने वा लक्षणा स्वीकार्या तदपेक्षया
आवश्यके उपस्थिते कर्तृत्वे एव लक्षणाम् अङ्गीकृत्य तत्र एकत्वान्वयः युक्तः। कर्ता तु लक्षणीयः एव, तर्हि तत्र उपरि विद्यमानं कर्तृत्वं लक्ष्यते, तावन्मात्रेण उपपत्तिरस्ति इत्येवम्। अतः तदपेक्षया अतिरिक्त अर्थलक्षणाद्यपेक्षया लक्ष्यतावच्छेदकत्वेन उपस्थितं यत् कर्तृत्वं तत्रैव पुनः लक्षणं स्वीकृत्य कर्तृत्वमेव कर्तारं त्यक्त्वा कर्तृत्वमेव लक्ष्यते इत्येवम्। कर्तृत्वे एव लक्षणाम् अङ्गीकृत्य तत्र एकत्वान्वयः युक्तः। अतः उपस्थितलक्षितकर्तृत्वान्वयेनैव उपपत्तौ कर्ता च उपस्थितः पुनः तद् लक्ष्यते च, तत्रैव एकत्वान्वयः यदि उपपादयितुं शक्यते। अनुपस्थितसंसर्गमिथुनाभिप्रायकत्वकल्पनं न युक्तम्, न अनुपस्थितसंसर्गमिथुनाभिप्रायकत्वकल्पनं युक्तम् इत्येवम्। अतः तन्त्ररत्नाद्युक्तः अंशः न युज्यते। अतः कर्तृत्वाभिप्रायेणैव एकवचनम् उपपादनीयं भवति इत्येवम् अंशः निरूपितः। इदानीं पुनः स्वर्गपदसामानाधिकरण्येपि स्वर्गपदः स्वर्गकामपदः स्वर्गकामपदसामानाधिकरण्येपि आख्यातस्य कर्तृत्वलक्षकत्वसमर्थनम्। यदपि तत्र समानाधिकरणं स्वर्गकामपदम् तत्र यजेत स्वर्गकामः अस्ति, स्वर्गकामः इति प्रथमा अस्ति, यजेत इत्यपि। अतः अत्र स्वर्गकामपदसमानाधिकरणम् आख्यातमस्ति, अथवा आख्यातपदसमानाधिकरणं स्वर्गकामपदमस्ति इत्येवम्। तर्हि समानाधिकरणं नाम किम् इति चेत् सामानाधिकरणे नाम समानार्थबोधकत्वम् इत्येवं वक्तव्यम्। पदयोः सामानाधिकरणे नाम समान अर्थबोधकत्वम् इत्येवम्। स्वर्गकामशब्दः कर्तारं बोधयति, स्वर्गं कामयते यः पुरुषः इति उपलक्षणं भवतु, स्वर्गं कामयते यः इति कर्तारं बोधयति, सः यजेत, स्वर्गकामकर्तृकः यागः। तर्हि स्वर्गकामः इति कर्तृपरशब्दः अस्ति। यजेत इत्यत्रापि कर्ता बुध्यते चेत् समानार्थबोधकत्वरूपं सामानाधिकरण्यं घटते। यदि कर्ता नैव बुध्यते, कर्तृत्वमेव बुध्यते इति यदि उच्यते, तर्हि तत्र सामानाधिकरण्यं न घटते। सामानाधिकरण्यं तु अनुभवसिद्धमस्ति, लोकानुभवसिद्धं सामानाधिकरण्यमस्य समानार्थबोधकत्वम् इत्येवं रूपेण। तर्हि तन्न घटते। चैत्रः गच्छति इत्यादिषु सामानाधिकरण्यमस्ति। चैत्रः गच्छति, चैत्रौ गच्छतः, चैत्राः गच्छन्ति इत्येवं तत्र कर्तृ अनुरोधेन संख्या भिद्यते। अतः सामानाधिकरण्यमस्ति। तद्वत् अत्रापि वक्तव्यं, यजेतस्वर्गकामः इत्यत्रापि वक्तव्यं। अर्थभेदः अस्ति इति कृत्वा सामानाधिकरण्यं न घटते। अतः कर्तृत्वे लक्षणे इत्यपि वक्तुं न शक्यते किल इत्यभिप्रायेण शङ्का। यदपि तत्र आख्यातपदसामानाधिकरणं स्वर्गकामपदं तदपि न कर्तृपरम्, अपि तु लक्षणया अपेक्षितस्वर्गाख्यभाव्यपरमेव इत्येवं। तत्र कर्तृपरत्वं नास्त्येव। समानाधिकरणं कथम् इति वयम् अग्रे उपपादयिष्यामः। वस्तुतः तत् कर्तृपरमेव नास्ति। यदि तत् कर्तृपरं स्यात् तर्हि तत् सामानाधिकरण्यं कर्तृपरत्वेन यदि विवक्षा स्यात् तर्हि तत् सामानाधिकरण्यं रक्षणीयम्, अतः कर्ता इत्येवम्। अत्रापि कर्ता लक्षणीयः इत्यादि स्यात्। स्वर्गकामपदं कर्तृपरमेव नास्ति इत्येवं। तर्हि किं परम् इति चेत् लक्षणया अपेक्षितस्वर्गाख्यभाव्यपरमेव। स्वर्गकामशब्दस्य लक्षणया स्वर्गपरत्वं, स्वर्गरूपभाव्यपरत्वं नाम उद्देश्यपरत्वम् इत्येवम् इति। प्रथमा च तत्रत्या लक्षणया कर्मत्वार्थिका इति। कर्मत्वार्थिका स्वर्गकामः इत्यत्र प्रथमा कर्मत्वं बोधयति लक्षणया। अतः स्वर्गकामशब्देन स्ववृत्तिकामनाविषयत्वम् इत्येवं सम्बन्धेन स्वर्गः लक्ष्यते। प्रथमया सामान्यतः एवं वक्तुं शक्यते, कर्तृत्वमर्थः सत्यं कर्मत्वं रक्षणीयं, कर्तृत्वनिरूपककृतिनिरूपितत्वं कर्मत्वे अस्ति, स्वनिरूपकनिरूपितत्वसम्बन्धेन कर्मत्वमत्र लक्ष्यते।
अतः प्रथमा च तत्रत्या लक्षणया कर्मत्वार्थिक इति न तत्सामानाधिकरण्यबलेनापि आख्यातेन आश्रयलक्षणम् अतः तत् सामानाधिकरण्यमस्ति कर्तृपर स्वर्गकामपदसामानाधिकरण्यमस्ति इति कृत्वा आख्यातेनापि कर्ता लक्षणीयः इति शङ्का न युज्यते अतः न तत्सामानाधिकरण्यबलेन स्वर्गकामपदसामानाधिकरण्यबलेन आख्यातेन आश्रयलक्षण आख्यातेन आश्रयः लक्षणीयः इति तु न इत्येवम् किमर्थं तस्य कर्तृपरत्वमेव नास्ति स्वर्गपरत्वमेव अस्ति यद्येवमुच्यते तर्हि तत्र प्रथमा कथं स्यात् यतोहि प्रथमा प्रयोजकं रूपं वक्तव्यं स्ववृत्ति इत्यादि यद्वृत्तिकारकत्वं सान्वये क्रियाप्रतिपादिकेन पदेन वृत्त्या प्रतिपाद्यते तत्त्वम् इत्येवं वक्तव्यम् अस्ति चेदेव प्रथमा तत्र वक्तुं शक्यते प्रकृते इदानीं कर्तृपरत्वम् इति नास्ति यत् तद्वृत्तिकारकत्वम् इत्यादि यदि वदामः तर्हि स्वर्गकामशब्दस्य स्वर्गः अर्थः लक्षणया तर्हि तद्वृत्तिकारकत्वं कर्मत्वादिकं स्वान्वयिनी क्रिया यजेते इति क्रिया तत्र तद्वाचकं पदम् अथवा तद्बोधकं पदं तत्र यजेते इति तत्र आख्यातं तेन आख्यातेन वृत्त्या कर्मत्वं न प्रतिपाद्यते तर्हि तत्र द्वितीयादिकं स्यात् प्रथमा कथं स्यात् इत्येवमापत्तिरस्ति अतः तत्र उच्यते प्रथमाप्रयोजकरूपं तु सर्वत्र कर्तृत्वोक्तिरेव तत् प्राथमिकबोधवेलायामिति पूर्वं निरूपितं प्राक् वादे नाम कर्तृत्वलक्षणवादे तत्र यूपः एवञ्च औदुम्बरो यूपो भवति स्वर्गकामो यजयते इत्यादिषु स्थलेषु वृत्त्या प्रतिपाद्यते इत्यत्र प्राथमिकशाब्दबोधः ग्राह्यः इत्येवम् उक्तम् अतः अत्र प्राथमिकशाब्दबोधः उपपादयितुं प्राथमिकशाब्दबोधमादाय प्रथम उपपद्यते परन्तु अत्र विचारः अन्यः अस्ति मया अवतरणिका अन्यथा उक्ता प्रथमाप्रयोजकरूपम् इति तत्र एवं वक्तव्यं यद्वृत्तिकारकत्वं स्वान्वयिक्रियाप्रतिपादकेन पदेन वृत्त्या प्रतिपाद्यते इत्येवमस्ति तत्र इदानीं प्राथमिकबोधे एव प्राथमिकबोधे स्वर्गकामपदेन कर्ता एव बुध्यते तत्र यद्वृत्ति स्वर्गकामवृत्ति यत् कर्तृत्वरूपं कारकं तद् वाचक नाम तदन्वयि तादृशस्वर्गकामस्य अन्वयि नाम तत्कर्तृत्वान्वयि यत् अन्वयिनी या क्रिया तद्बोधकपदेन वृत्त्या कर्तृत्वं प्रतिपाद्यते एव अतः तत्रापि श्रमः नास्ति यदि कर्ता इत्यादिकम् उक्तं स्यात् तर्हि अन्यस्मिन् स्थले कर्ता बुध्यते अत्र कर्तृत्वमस्ति तर्हि अभिहितत्वपरिष्कारः न घटते इत्येवं चेत् परन्तु उभयत्रापि कर्तृत्वोक्तिरस्ति एव अतः चैत्रः गच्छति इत्यस्मिन् स्थले विशेषणविधया कर्तृत्वं बुध्यते यजेतस्वर्गकामः इत्यस्मिन् स्थले विशेष्यविध एव कर्तृत्वं बुध्यते अतः अनुपपत्तिर्नास्ति तदेव अत्र उच्यते प्रथमप्रयोजकरूपं तु सर्वत्र कर्तृत्वोक्तिः कर्तृत्वाभिधानम् अस्ति चेत् प्रथमा भवति सा परं कर्तृत्वप्रकारिका कर्तृत्वविशेषिका वा इत्यन्यदेतत् कर्तृत्वोक्तिः कर्तृत्वप्रकारिका वा स्यात् कर्तृत्वविशेषिका वा स्यात् कर्तृत्वप्रकारिका को भवति अन्यस्मिन् स्थले रामः ग्रामं गच्छति इत्यादौ कर्तृत्वप्रकारिका कर्तृत्वोक्तिः यजेतस्वर्गकामः इत्यत्र कर्तृत्वविशेषिका कर्तृत्वोक्तिरस्ति इति इत्येतत् अन्यदेतत् तत्र अस्माभिः इदं न क्रियते विशेषतः इत्थमेव अपेक्षते कर्तृत्वप्रकारिका एव अपेक्षते इत्यादि निर्बन्धः न क्रियते अतः प्रथमप्रयोजकरूपं तु अस्ति एव अतः सिद्ध आख्यातेऽपि कर्तृत्वादिलक्षण आख्यातेनापि कर्ता कर्म भावश्च तत्र तत्र यथा प्रयोगं लक्ष्यते इति तु सिद्धम् इत्येवम् अत्र व्याख्यानं ननु यजेतस्वर्गकामः इति विधिवाक्ये इति विधिवाक्ये स्वर्गकामपदस्य स्वर्गकामनावद्बोधकतया तत्सामानाधिकरण्यबलेन आख्यातस्य कर्तृलक्षकत्वं युक्तम् अत आह यदपीति यजेतस्वर्गकामः इति विधिवाक्यम् एतद्वाक्यमादाय विचारः क्रियमाणः अस्ति तत्र स्वर्गकामपदम् अस्ति तत्र स्वर्गकामशब्दस्य
कः अर्थः इति चेत् स्वर्गकामनावान् अर्थः। स्वर्गकामनावत् बोधकतया स्वर्गविषयक इच्छावान् यः पुरुषः तद्बोधकत्वं स्वर्गकामपदस्य अस्ति इति। अतः तत् सामानाधिकरण्यबलेन तत्सामानाधिकरण्यं नाम तादृशस्वर्गकामनावत् पुरुषबोधक स्वर्गकामपदसामानाधिकरण्यम् आख्यातस्य अस्ति इति कृत्वा कर्तृलक्षकत्वं युक्तं सामानाधिकरण्य नाम समानार्थबोधकत्वम् अपेक्षते। अतः कर्तृलक्षकत्वमेव तत्र भवतु। अतः यदपि इति तदर्थमारब्धम्। तत्र आख्यातपदसामानाधिकरण्यं तत्र नाम विधिवाक्ये जेतस्वर्गकाम इत्यादि विधिवाक्ये कर्तृपरं तदपि न कर्तृपरमिति। कर्तृपरं नाम कर्तृबोधक तदपि न कर्तृपरं स्वर्गकामपदमपि कर्तृबोधकं न इत्येव। लक्षणया उपस्थितस्वर्गाख्यभाव्यपरमेव इति तत्र उक्तम्। लक्षणया समुदायलक्षणतया स्वर्गकामे इति तत्र स्वर्गकामः इत्यत्र एकं पदं नास्ति इति कृत्वा समुदाये लक्षणः स्वीक्रियते। स्वर्गकाम इति समग्र इत्यस्य न स्वर्गं कामयते इति स्वर्गकामः उपपदसमासः अस्ति। तथा सति स्वर्गशब्दस्य पृथक् शक्तिः धातोः पृथक् शक्तिरस्ति। तर्हि अत्र कथं लक्षणम् इति चेत् अस्माकं तु बोध्यसम्बन्धः लक्षणः अतः समुदायलक्षणः स्वीक्रियते। स्वर्गकामः इत्यत्र वस्तुतः पदद्वयमस्ति। स्वर्गः इति एकः शब्दः अनन्तरं धातुः एकः अस्ति इति कृत्वा अतः समुदायलक्षणः स्वीक्रियते। तया लक्षणया इत्येवम् उपस्थितं लक्षणया उपस्थित इत्येवमस्ति। विशेषणतया उपस्थितं यत् स्वर्गाख्यं भाव्यं साध्यं तद्बोधकमेव। कथम् उपस्थितम् इति चेत् विशेषणतया उपस्थितं स्वर्गविषयककामनावान् इत्यत्र विशेषणतया स्वर्गः उपस्थितः। तादृश उपस्थितः यः स्वर्गः स एव साध्यरूपः अस्ति भाव्यरूपश्च अस्ति परत्वमेव स्वीक्रियते इति। प्रथमा च तत्रत्य स्वर्गकामपदोत्तरं विद्यमान तत्रत्य नाम स्वर्गकामपदोत्तरं विद्यमान लक्षणया साम्प्रतिक्यतया साम्प्रतिकी लक्षणतया लक्षणयन्त्येवम् अनन्तरं सार्वत्रिकी नास्ति। यत्र अनुभवतिरस्ति तत्र एव लक्षणः स्वीक्रियते साम्प्रतिकी लक्षणः अस्ति तया लक्षणया अत्र एवं निरूपणं क्रियते इत्येवम्। अयमर्थः यजेतस्वर्गकामः इत्यादौ त्र्यंशभावनायाः विधिबलात् इष्टसामान्यभाविकायाः इष्टविशेषाकाङ्क्षा भाव्यविशेषेण पूरणीया। एतस्वर्गकामः इति अस्ति तत्र त्र्यंशभावना साध्यं साधनमिति इत्येवं विषये आकाङ्क्षात्रयमस्ति तत्तद्विषये आकाङ्क्षाः वर्तन्ते। तत्र विधिबलात् भाव्यकत्वम् अवधारितं। विधिरस्ति चेत् इष्टसामान्यं भाव्यत्वेन अपेक्षते एव इति तु प्रथमतः एव अवधारितमस्ति। तद्विशेषः कः इति तु जिज्ञास्यते। अतः इष्टविशेषाकाङ्क्षा सामान्यं तु ज्ञातम् इष्टविशेषाकाङ्क्षा तु वर्तते। तत् केन पूरणीयम् इति चेत् भाव्यविशेषेण इदं पूरणीयम्। इयम् आकाङ्क्षा पूरणीया अस्ति भाव्यविशेषेण। इष्टविशेषः अस्ति चेत् इयम् आकाङ्क्षा पूर्णा भवति इत्येवम्। यद्यपि स्वर्गकामविशेषणबलात् स्वर्गकामनिष्ठ अनुष्ठाने स्वर्गज्ञानं लभ्यते तथापि स्वर्गकामपदार्थस्य कर्तृत्वेन अन्वयेन आर्थिकस्वर्गविषयत्वज्ञानात् सा न निवर्तते। न हि इष्टं किं भावेत् इति सम्बन्धः घटते। शाब्दी हि आकाङ्क्षा शब्देनैव पूर्यते इति न्यायात्। तत्र एवं प्रश्नः वक्तुं शक्यते इष्टविशेषाकाङ्क्षा भाव्यविशेषेण पूरणीया स्वर्गकामशब्द अतः एव स्वर्गकामशब्दस्य स्वर्गे लक्षणा इत्येवं सामान्यतः निरूपणम् अस्ति। एवं कथनं मास्तु लक्षणादिकं मास्तु स्वर्गकामशब्दस्य स्वर्गः एव अर्थः भवतु क्षन्तव्यः स्वर्गकामः पुरुषः एव अर्थः भवतु पुरुषः इत्युपलक्षणं तादृश इच्छावान् एव अर्थः भवतु
तत्र विशेषणविधया स्वर्गः उपस्थितः अस्ति इति कृत्वा तदेव भाव्यम् इत्येवं निश्चेतुं शक्यते। भाव्यविशेषाकाङ्क्षा अस्ति, इष्टविशेषाकाङ्क्षा अस्ति। कर्तृविशेषणतया उपस्थितस्य स्वर्गस्यैव भाव्यत्वं विशेषत्वेन ग्रहणं कर्तुं शक्यते किल इति। यद्यपि स्वर्गकामविशेषणबलात् स्वर्गकाम इति अर्थस्य विशेषणमस्ति स्वर्गः तद्बलात् स्वर्गकामनिष्ठ अनुष्ठाने स्वर्गज्ञानं लभ्यते। स्वर्गकामनिष्ठ अनुष्ठानं नाम स्वर्गकामसम्बन्धि कृतिः इत्यादिकं यदि उच्यते तत्र स्वर्गविषयककामनावान् पुरुषः तत्समवेता कृतिः इत्यदि उच्यते इति सामान्यतः स्वर्गकामः कर्तृत्वेन कृतोऽन्वेति इति तथा निरूपणं क्रियते चेद् स्वर्गज्ञानं तु लभ्यते। स्वर्गज्ञानं नाम इष्टविशेष ज्ञानं तु लभ्यते। यतोहि स्वर्गकामः इत्युक्तं चेत् स्वर्गज्ञानं जातमेव अस्ति, इष्टविशेषज्ञानं सम्पादितमेव अस्ति। तथापि यद्यपि इष्टविशेषज्ञानं तु एवं रीत्यापि भवितुमर्हति यद्यपि तथापि स्वर्गकामपदार्थस्य कर्तृत्वेन अन्वयेन आर्थिकस्वर्गविषयत्वज्ञानात् स न निवर्तते। तर्हि स्वर्गकामपदस्य यः अर्थः पुरुषः सः कर्तृत्वेन अन्वयति कृतौ। तर्हि स्वर्गकामकर्तृका कृतिः इत्येवम् अन्वयः जातः। इदानीं भवता यदुक्तं स्वर्गकाम इति बलादेव स्वर्गस्य ज्ञानं सम्पन्नं विशेषज्ञानम् इष्टविशेषज्ञानं सम्पन्नम् इति इदं सर्वम् आर्थिकमस्ति। अतः आर्थिकस्वर्गविषयत्वज्ञानं यदस्ति एतादृशज्ञानम् एतादृशज्ञानात् इष्टविशेषाकाङ्क्षा न निवर्तते। सा न निवर्तते नाम इष्टविशेषाकाङ्क्षा न निवर्तते। किमर्थं न हि इष्टं किं भावयेत् इति सम्बन्धः घटते। यतोहि स्वर्गकामकर्तृकृतिः इत्यदि निरूप्यते किमिष्टं भावयेत् इति आकाङ्क्षा स्वर्गकामकर्तृसमवेता कृतिः इत्यनेन न पूर्यते इति कृत्वा अतः न हि इष्टं किं भावयेदिति सम्बन्धः घटते। किमर्थं शाब्दीः आकाङ्क्षा शब्देनैव पूर्यते इति न्यायः। तत्र भाव्याकाङ्क्षा शाब्दी अस्ति तर्हि तत्र शब्देनैव शब्देन उपस्थाप्यः एव अर्थः तत्र आकाङ्क्षां पूरयितुं प्रभवति इत्येवम् इति। किञ्च कामविशेषणत्वेन अन्वितस्य स्वर्गस्य पुनर्भाव्यत्वेन अन्वयः न सम्भवति। तत्र एवं सर्वदा न भवति। क्वचित् आकाङ्क्षा अन्यादृशी इयं शाब्दी आकाङ्क्षा इति सामान्यतः कृतेः तथा सकर्मकस्थले तु तथा वक्तुं शक्यते, कृतिस्थले तथा वक्तुं शक्यते। परन्तु अर्थतः अपि निवर्तते चेदपि क्वचित् श्रमः न भवति। तत्र पुनः शब्देनैव पूरणीयमिति निर्बन्धः नास्ति इत्येवम् अर्थतः क्वचन आकाङ्क्षा शान्ता भवति चेदपि घटते इत्येवमपि क्वचित् दृश्यते। अतः तत्र उच्यते किञ्च कामविशेषणत्वेन अन्वितस्य स्वर्गस्य यदि स्वर्गकामः इति शब्दः पुरुषपरः स्यात् तर्हि कामनायाम् इच्छायां विशेषणत्वेन स्वर्गः अस्ति। स्वर्गः प्रकारः सः कामनायाम् अन्वयति नाम धात्वर्थे अन्वयति। धात्वर्थो नाम स्वर्गकामः इत्यत्रापि कश्चन धात्वर्थः प्रविष्टः अस्ति इति कृत्वा तथा उक्तं। धात्वर्थे नाम तत्र तादृशकृतौ तत्र अन्वयति। अनन्तरं पुनः तत्र पुरुषः अधः अस्ति। अतः स्वर्गः कामना पुरुषः इत्येवं प्रकारविशेषभावः अस्ति। स्वर्गः अत्यन्तं प्रकारः, पुरुषः अत्यन्तं विशेष्यः अस्ति, कामना मध्ये अस्ति। अतः कामनायां स्वर्गः अन्वयति इत्येवम्। कामविशेषणत्वेन अन्वितस्य स्वर्गस्य इच्छाविशेषणत्वेन अन्वितस्य स्वर्गस्य पुनर्भाव्यत्वेन अन्वयः न सम्भवति। साध्यत्वेन अन्वयः पुनः उच्यमानः अस्ति तत्तु वक्तुं न शक्यते। एकत्र अन्वितस्य अपरत्र अन्वयः न भवति। अतः इष्टविशेषाकाङ्क्षापूरकत्वेन भावनापेक्षितभाव्यविशेषसमर्पकपदान्तराभावे फलेच्छावतः पुरुषस्य कर्तृत्वेन अर्थात् प्राप्तेः अविशेषकरं स्वर्गकामोदं व्यर्थं सत् तत् सार्थक्यान्यथानुपपत्य कामविशेषणीभूतस्वर्गपरमेव लक्षणमङ्गीकृत्य स्वर्गाख्यभाव्यसमर्पकपरमेव इत्येवं स्वीक्रियते। इष्टविशेषाकाङ्क्षापूरकत्वेन
भावनापेक्षितभाव्यविशेषसमर्पकपदान्तराभावे इष्टविशेषाकाङ्क्षा पूरणार्थं भावनाविशेषसमर्पकपदान्तरं किञ्चिन्नास्ति। व्रीहीन् अवहन्ति इत्यत्र व्रीहिशब्दः अस्ति, तद्वत् किञ्चिन्नास्ति इति। किञ्च फलेच्छावान् यः पुरुषः, स्वर्ग इच्छावान् स्वर्गकामः यः पुरुषः, तस्य कर्तृत्वम् अर्थतः अपि वक्तुं शक्यते। यदि स्वर्गस्य उद्देश्यत्वम् उच्यते, स्वर्गोद्देशक स्वर्गोद्देशेन किञ्चित् विधीयते, कः तत्र कर्ता भवति? यः स्वर्गं कामयते स एव कर्ता भवति। अतः स्वर्गकामपुरुषस्य यत् कर्तृत्वेन बोधः सः अर्थतः अपि लभ्यते। अतः फलेच्छावतः पुरुषस्य कर्तृत्वेन अर्थात् प्राप्यते। यदि स्वर्गस्य उद्देश्यत्वम् उक्तं, तदिच्छावान् कर्ता, तदिच्छावान् यः पुरुषः तस्य कर्तृत्वम् इत्येवम् अर्थतः लभ्यते। अतः स्वर्गकामपदम् अविशेषकरं सद् व्यर्थं भवति। विशेषतः पुरुषम् एतद्विना तादृशपुरुषः नैव लभ्यते इत्यादि स्थितिर्नास्ति। पुरुषः प्रमाणान्तरेणापि ज्ञातुं शक्यते इति स्वर्गस्य भाव्यत्वमस्ति। स्वर्गकामस्य कर्तृत्वं प्रमाणान्तरेणापि ज्ञातुं शक्यते। अतः इदमत्यन्तं व्यर्थं स्यात्। यतोहि अनेन पदेन भाव्यपूरणमपि न क्रियते, अनन्तरं पुरुषविशेष इत्यादि उच्यते। पुरुषविशेषः अन्यथापि ज्ञातुं शक्यते इत्येवम्। यदि पुरुषः भाव्यपरत्वं स्वीक्रियते, पुरुषः अन्यथापि ज्ञातुं शक्यते। पुरुषपरत्वं स्वीक्रियते चेत् भाव्यम् अन्यथा ज्ञातुं न शक्यते, क्षमः अस्ति इत्येवम्। अतः अन्यथैव स्वीकरणं क्रियते। अतः तत् सार्थक्यान्यथानुपत्य, सर्वकामपदसार्थक्यान्यथानुपत्य कामविशेषणीभूतस्वर्गपरमेव तत्पदमित्येवं स्वीक्रियते। लक्षणमङ्गीकृत्य स्वर्गाख्यभाव्यसमर्पकपरमेव। तथा च स्वर्गभाविकायां भवनाय परिशेषाद् योग्यतया यागस्य करणत्वेनान्वयात् यागेन स्वर्गं भवेदित्यर्थः सिद्ध्यति। स्वर्गभाविका भावना परिशेषः तत्र यागः करणत्वेनान्वयति भावार्थाद्यधिकरणन्यायेन। अतः यागेन स्वर्गं भवेदित्यर्थः तत्र सिद्ध्यति। एवञ्च स्वर्गयागयोः साध्यसाधनभावप्रतीतिः शब्दतः एव सुलभा, शब्दतः एव अस्माभिः सम्पादयितुं शक्यते। अतः स्वर्गकामशब्दः कर्तृपरो न, अपि तु लक्षणे अपेक्षितस्वर्गाख्यभाव्यपरः एव स्वर्गकामशब्दः इत्येव। ननु स्वर्गकामशब्दार्थः अधिकारित्वेनान्वयति, स्वर्गादिभाव्यविशेषवाचकद्वितीयान्तपदमध्याह्रियते। स्वर्गकामः स्वर्गं यागेन भवेदिति वाक्यार्थः। तथा च स्वर्गकामपदस्य कर्तृसमर्पकत्वेन तदनुरोधेन आख्याते आश्रयलक्षणा युक्ता एव इति चेत् एवं भवतु। भवता स्वर्गकामशब्दस्य शक्यार्थस्त्यज्यते, स्वर्गरूपलक्ष्यार्थः स्वीक्रियते, तथा मास्तु, लक्षण इत्यादिकं मास्तु। तत्र एवं वदामः, स्वर्गकामशब्दार्थः अधिकारित्वेन अन्वेति, शक्यार्थः एव अधिकारित्वेन अन्वेति भावनाय। तर्हि आकाङ्क्षा अस्ति, इष्टविशेषाकाङ्क्षा अस्ति, स्वर्गादिभाव्यविशेषवाचकद्वितीयान्तं पदमध्याह्रियते। तादृश आकाङ्क्षापूर्ण अशाब्दं शाब्देनान्वेति इत्यादिकम् उक्तम्, एकत्रान्वितस्य अपरत्रान्वयो न भवति इत्यादिकमप्युक्तम्। अतः अध्याहारः भवतु। इदानीं श्रमः नास्ति, यतोहि इदानीं स्वर्गः पदार्थान्तरं जातम्, एकत्रान्वितस्य इत्यादि क्व भवति? एकेन पदेन उपात्तस्य उभयत्रान्वये अयं श्रमः। द्वाभ्यां पदाभ्यां यदि एकः एव पदार्थः उपस्थापितः, तर्हि अन्यत्रान्वयः इष्यते एव, श्रमः नास्ति। अतः अध्याहारः क्रियते। अतः पूर्वोक्तः यो यः दोषः सः सर्वोऽपि वारितः भवति। इष्टविशेषाकाङ्क्षापि पदेनैव पूरिता भवति, लक्षणापि न स्वीकृता भवति, न विधौ परशब्दार्थः इति न्यायोपि रक्षितः भवति। अतः स्वर्गकामः स्वर्गं यागेन भवेदिति वाक्यार्थः भवतु। अत्र इदानीं स्वर्गकामशब्दः कर्तृपरः जातः, अधिकारित्वेन अन्वेति नाम कर्ता एव अस्ति इति। स्वर्गकामपदस्य कर्तृसमर्पकत्वेन तदनुरोधेन आख्यातस्य कर्तरि एव लक्षणा भवतु, आश्रयलक्षण एव युक्ता। कथं भवता कर्तृत्वं लक्ष्यते इत्याद्युच्यते इति चेन्न फलापेक्षायाः प्राथमिकत्वात्। प्रथमतः विधेः उद्देश्याकाङ्क्षा भवति, किं कुर्यादिति किं कुर्यादित्येव प्रथमतः भवति, कः कुर्यादिति तु न, कुर्यात् किं कुर्यात् इत्येव, तदुत्तरकाले कः कुर्यादित्येव। अतः प्रथमतः फलापेक्षा वर्तते, तदनुरोधेन
या प्रथमतः आकाङ्क्षा अस्ति सा पूरणीया इत्येवम्। यदि इष्टविशेषान्वयात् प्रागेव स्वर्गकामस्य अधिकारित्वेन अन्वयः तदा स्वर्गकामः यागेनेष्टं भावयेत् इति प्राथमिकबोधे स्वर्गातिरिक्तस्यैव भाव्यत्वेन अवगमात् तद्वाचकपदान्तरमेव विशेषबोधाय अध्याह्रियेत न तु द्वितीयान्तं स्वर्गपदम्। सामान्यतः उच्यते तथा निर्बन्धः नास्ति। यदि इष्टविशेषान्वयात् प्रागेव सर्वकामस्य अधिकारित्वेन अन्वयः इष्टविशेषान्वयः नास्ति प्राथमिकत्वं नाङ्गीक्रियते कालान्तरे कथञ्चित् अन्वयः भवतु इत्येवम् उच्यते। स्वर्गकामशब्दस्य कर्तृपरत्वमेव भवतु स्वर्गकामसमवेता कृतिः इत्येवम् अधिकारित्वादिना अन्वयः। तर्हि कथं बोधो भवति स्वर्गकामः यागेन इष्टं भावेत् इत्येवं बोधो भवति। तत्र इष्टं भावेदित्यनेन इष्टत्वावच्छिन्नम् अवधारितमस्ति। अतः स्वर्गातिरिक्तस्यापि भाव्यत्वेन अवगमः अस्ति। एवकारः अप्यर्थकः स्वर्गातिरिक्तस्यापि भाव्यत्वेन अवगमः जातः यागेन इष्टत्वावच्छिन्नं यागेन भावेदित्येवम्। अतः तद्वाचकपदान्तरमेव विशेषबोधाय अध्याह्रियेत। एवम् अन्यत् किञ्चित् सर्वेभ्यः इत्येवं किञ्चित् उच्यते सर्वेभ्यः दर्शपूर्णमासः इतिवत् सर्वादिशब्दः एव अध्याह्रियेते न तु द्वितीयान्तं सर्वकृतं स्वर्गपदमेव अध्याह्रियते इति निर्बन्धो न स्यात् इत्येवं। वस्तुतः इदं दूषणं न भवति सामान्यतः उक्तं। यदि तु प्रथमतः इष्टसामान्य अवगतौ तद्विशेषाकाङ्क्षाशमनाय द्वितीयान्तस्वर्गपदाध्याहारेण स्वर्गरूपविशेषस्य भाव्यत्वेन अन्वयानन्तरं स्वर्गकामस्य अधिकारित्वेन अन्वयः स्वीक्रियते यागेन स्वर्गं भावयेत् स्वर्गकामः इति तदा स्वर्गकामपदस्य वैयर्थ्यम्। यदि तु प्रथमतः एव अध्याहारः क्रियते प्रथमतः नाम स्वर्गकामस्य कर्तृत्वेन अन्वयात् पूर्वमेव अधिकारित्वेन अन्वयात् पूर्वमेव इष्टविशेषाकाङ्क्षा प्राथमिकी वर्तते इति कृत्वा झटिति स्वर्ग इति द्वितीयान्तं पदमध्याहृत्य स्वर्गं यागेन भावयेत् कः स्वर्गकामः इत्येवम् उत्तरकाले स्वर्गकामपद अर्थस्य अन्वयं स्वीकृत्य यदि निरूपणं क्रियते तर्हि स्वर्गकामपदमेव व्यर्थं भवति। किमर्थं स्वर्ग उद्देशिककृतिश्चेत् तत्र कः अधिकारी स्वर्गं यः कामयते स एव अधिकारी यः पुत्रं कामयते स्वर्गं न कामयते सः तत्र अधिकारी भवति वा स्वर्गोद्देशककृतौ नैव भवितुमर्हति। अतः उद्देश्यं लब्धं चेत् पुनः स्वर्गकामपदम् अत्यन्तम् अनपेक्षितं भवति। अतः करोत्यर्थभूतायाः प्रत्ययोपात्तायाः नित्यं सकर्मिकायाः भावनायाः प्रथमतः कर्मविशेषाकाङ्क्षा एव स्वारस्योत्पद्यमाना कर्मविशेषान्वयं विना न उपशाम्यते इति कर्मविशेषसम्बन्धार्थं स्वर्गकामपदस्यैव लक्षणया स्वर्गरूपभाव्यपरत्वं युक्तम् इति। तत्र भावनायाः कर्माकाङ्क्षा किमर्थं प्राथमिकी इत्येवं तत्र निरूपणमस्ति। किमर्थं प्रथमतः स्वर्गः एव अन्वेति इत्याद्यंशः अत्र समीचीनतया निरूपितः। करोत्यर्थभूता प्रत्ययोपात्ता भावना अस्ति। करोतेर्यः अर्थः स एव आख्यातस्याप्यर्थः इति। सा च पुनः सकर्मिका करोतिः सकर्मकः धातुः अस्ति इति कृत्वा अस्याः कृतेः अपि सकर्मकत्वं वक्तव्यं। सकर्मिकायाः भावना नित्यं सकर्मिकायाः भावनाय सर्वदा प्रथमतः कर्मविशेषाकाङ्क्षा एव स्वारस्योत्पन्नं प्रथमतः तर्हि सकर्मिका चेत् प्रथमतः कर्माकाङ्क्षा भवति। अतः कर्मविशेषान्वयं विना नोपशाम्यति यावत्पर्यन्तं विशेषः नान्वेति तावत्पर्यन्तं आकाङ्क्षा न शाम्यति। अतः कर्मविशेषसम्बन्धः वक्तव्यः। तस्मात् स्वर्गकामपदस्यैव लक्षणया स्वर्गरूपभाव्यपरत्वं स्वीक्रियते इत्येवम्। इयं प्राथमिकी आकाङ्क्षा अस्ति यतोहि सकर्मिका भावना अस्ति अतः प्रथमतः कर्मसम्बन्धः एव वक्तव्यः कर्मविशेषसम्बन्धश्च वक्तव्यः। न हि भावेदित्यनन्तरं किम् इत्याकाङ्क्षा उदयवत् कः केन कुत्र इत्याद्याकाङ्क्षा उदयति। भावेत् सम्पादयेत् किम् इत्येव प्रथमतः भवति केन कः कुत्र इत्यादि प्रथमतः नैव उदयति इत्येवम्। अतः येन इतरकारक यदि एवं स्यात् तर्हि इतरकारकाणां कर्मान्वयात् पूर्वमेव अन्वयः स्वीक्रियेत। सम्पादयेत् कः कुत्र केन इत्यादि प्रथमतः यदि जिज्ञासा भवति तर्हि कर्मान्वयात् पूर्वमेव इतरेषाम् अन्वयः तत्र स्वीक्रियेत परन्तु तथा नास्ति। अतश्च स्वर्गकामशब्दः लक्षणया स्वर्गाख्यभाव्यपरम् इत्येव वक्तव्यम्।
पक्षद्वयेपि श्रमः उक्तः। स्वर्गकामशब्दार्थः प्रथमतः भावनायामन्वयति। उत्तरकाले स्वर्गः अध्याह्रियते चेदपि श्रमः अस्ति। गौरवादिकं वा अस्ति। यदि स्वर्गपदस्य अध्याहारं कृत्वा प्रथमतः कर्मान्वयं स्वीकृत्य अनन्तरकाले स्वर्गकामस्य पुरुषस्य अन्वयः कर्तृत्वेन उच्यते चेदपि वैयर्थ्यमस्ति। अतः उभयथापि श्रमः अस्ति। अतः तदपेक्षया स्वर्गकामशब्दस्यैव लक्षणया स्वर्गः बोधकत्वं स्वर्गबोधकत्वं भवतु इत्येवम्। यज धातुरपि लक्षणया यागकरणत्वं सर्गकामपदोत्तरप्रथमापि तया कर्मत्वं प्रतिपादयति इत्येव युक्तं। यजधातुः स्वनिष्ठं करणत्वं लक्षयति। स्वर्गकामपदोत्तरप्रथमापि कर्मत्वं लक्षयति इति युक्तम्। अतः स्वर्गं यागेन भावयति इति वाक्यार्थः सिद्ध्यति। स्वर्गकामशब्दस्य फलपरत्वेपि यदि कामशब्दः नोच्चार्येत ततः स्वर्गपश्वादयः अस्य अभिप्रेताः समीहिताः इति नैव विज्ञायेत। अतः अवश्यं स्वर्गादीनां साध्यत्वप्रतिपादनार्थं कामपदम् आवश्यकम्। ननु तर्हि स्वर्गम् इत्येव स्वर्गं यजेत इत्येवं किञ्चिदुच्यतां। किमर्थं तत्र कामशब्दः किमर्थः वेदे सर्वत्र एवमेव दृश्यते। कामशब्दस्य अत्यन्तं वैयर्थ्यं स्यात् इति उच्यते। स्वर्गकामशब्दस्य फलपरत्वेपि नियततया यत्र यत्र इदानीं वेदे स्वर्गकामः इति श्रूयते सर्वस्यापि स्वर्गकामः पुत्रकामः इत्यादिषु स्थलेषु सर्वत्र स्वर्गपुत्रादिषु एव लक्षणा स्वीक्रियते। तर्हि कामशब्दः अनपेक्षितः इत्येव। यदि तत्र उच्यते तत्र यदि कामशब्दः न उच्चार्येत स्वर्गकामः इत्यादिषु स्थलेषु नित्यं फलपरत्वमेव अस्ति इति कृत्वा तावन्मात्रमेव वेदे भवतु कामशब्दः मास्तु इत्येव अतः तस्य उच्चारणम् यदि न क्रियेत ततः स्वर्गपश्वादयः अस्य अभिप्रेताः समीहिताः इति नैव विज्ञायेत। पशुकामः स्वर्गकामः इत्यादौ स्वर्गः पशुः इत्यादि अभिप्रेतः पुरुषस्य यस्य पुरुषस्य अभिप्रेतः समीहिताः इत्यादि नैव विज्ञायेत इति तदस्ति इति कृत्वा एव तस्य उद्देश्यत्वं स्वीकर्तुं शक्यते। अतः अवश्यं स्वर्गादीनां साध्यत्वप्रतिपादनार्थं तद् इच्छाविषयीभूतं तर्हि तदेव साध्यं भवति इत्येतत् प्रतिपादनार्थं कामपदम् आवश्यकम्। अतः क्वचिदपि कामपदस्य यः अर्थः सः न स्वीक्रियते चेदपि तदवश्यकं तदस्ति चेदेव स्वर्गस्य स्पष्टतया साध्यत्वप्रतिपत्तिर्भवति इत्येव। तत्सामानाधिकरण्यबलेनापि प्रथमान्तस्वर्गकामपदसामानाधिकरण्यबलेनापि तत्सामानाधिकरण्यबलेनापि आख्यातेन आश्रयलक्षणा नास्ति इत्येवं तत्र निरूपणं कृतम् इति कर्तृलक्षणवादः समाप्तः। उत्तरकाले पुनः भावनामुख्यविशेषत्ववादः उत्तरभागः अस्ति। लक्षितः कर्ता भावनां प्रति विशेष्यः न भवति इत्येवं कर्ता वा कर्तृत्वं वा न भवति इत्येवं निरूपणीयं। तद् अग्रिमकक्षायां पश्यामः। नमस्कारः।